सुतामुदाराम तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनश्चतां सामृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसान दन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णत मे गृहात् गन्धद्वारान् दुरादर्शा नित्यपुष्टाङ्गरीषिणीम् ईश्वरेकं सर्वभूतानां तामिहापह्वये स्वयं मनसः काममाकोतिं वाचस्सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भवकर्दम प्रियं वासे मे कुरे मातरं पद्ममालिनीम् आपस्रजन्तस्निग्धानि जग्ने तव स मे गृहे देवे मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णे यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावदाप्यो स्वा विन्द्ययं पुरुषानहं महादेव्ये च विद्महे विष्टपत्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयात् महालक्ष्मी नमः। ॐ तस्मै पञ्चमकं होतः प्रत्यशृणोत् स पञ्चहोतो भवत् पञ्चहोतो हवै नामैषः सम्वा एतं पञ्चहोतकुं सन्तं पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत अग्निर्नः पातकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विलक्षणम् अविरासञ्जहोतन यस्य भान्तिरश्वय यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्तिकाभिरपि संवसानः अग्निर्नो देवस्विते दधातु अपपापानं भरणे भरन्तु आवाहित महालक्ष्मी नमः। दीपं दर्शयामि महालक्ष्मी नमः। दीपं दर्शयामि दीपानन्तरम् आचमनीं समर्पयामि आचमान्तरं परिमळपत्रपुष्पाणि समर्पयामि। ओ oh।
दीपं दर्शयामि दीपानन्तरं सर्पयामि आचमान्तरं परिमल पत्रपुष्पाणि समर्पयामि रक्षां धारयामि नमस्करोमि। अथ कूर्मार्तिदीपं करिष्ये। ॐ सोमो वा एतस्य राज्यमातत्ते यो राजा संराज्यो वा सोमे नयते देवसुतामेतानि हविगुंसि भवन्ति एतावन्तो मे देवानागुं सभाः स एवास्मै सभां प्रयच्छन्ति स एनं पुनस्तवन्ते राज्याय देवसो राजा भवति बहुस्मै वक्ष्माये वक्ष्मदाभिकायै बहुव्रीर्यमाये बहुमासितिराये बहुहिरण्याये बहुस्तिकाये बहुराय स्पोषाये राजास्तु। ॐ या देवी सर्वभूते सोमात्ररूपेण संस्थिता नमस्तस्ते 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्ते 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 नमो नमः। ॐ या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्ते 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्ते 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 नमो नमः। महालक्ष्मी नमः। कूर्मार्तिदीपं दर्शयामि दीपार्त्य अनन्तरम् आजमसर्प्यामि आजमान्तरं परिमलपत्रपुष्पाणि समर्पयामि रक्षां धारयामि नमस्करोमि। तसूर्यार्ति दर्शनं करिष्ये। ॐ सोमो वा एतस्य राज्यमादत्ते यो राजा संराज्यो वा सोमे नियते देवसवामेतानि हविगुंसि भवन्ति एतावन्तो वै देवानागं सवाः त एवास्मै सवां प्रयच्छन्ति स एनं पुनस्तवन्ते राज्याय देवसो राजा भवति। ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्ते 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्ते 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्ते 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 नमो नमः। महादेव्ये च विद्महे विष्णुपत्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। महालक्ष्मी नमः। मङ्गलनीराजनं दर्शयामि नीराजनन्तरम् आचमः सर्पयामि आचमान्तरं परिमलपत्रपुष्पाणि समर्पयामि रक्षां धारयामि नमस्करोमि। इन्दिरा रमण गोविन्द गोविन्द हर नमः पार्वती पतये हर हर महादेव। महालक्ष्मी नमः। नीराजनं दर्शयामि नमस्करोमि